अथ महाकविकालिदासविरचितं मेघदूतं पूर्वमेघः। कश्चित्कान्ताविरहगुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तङ्गमितमहिमा वर्षभोग्येन भर्तुः। यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु। तस्मिन्नद्रौ कतिचिदबला विप्रयुक्तः स कामी नीत्वा मासान् कनकवलयभ्रंशरिक्तप्रकोष्ठः। आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानुं वप्रक्रीडा परिणतगजप्रेक्षणीयं ददर्श। तस्य स्थित्वा कथमपि पुरः कौतुकाधानहेतोः अन्तर्बाष्पश्चिरमनुचरो राजराजस्य दध्यौ। मेघालोके भवति सुखिनोऽप्यन्यथा वृत्तिचेतः कण्ठाश्लेषप्रणयिनि जने किं पुनर्दूरसंस्थे। प्रत्यासन्ने नभसि दयिता जीवितालम्बनार्थी जीमूतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिं। सप्रत्यग्रैः कुटजकुसुमैः कल्पितार्घाय तस्मै प्रीतः प्रीतिप्रमुखवचनं स्वागतं व्याजहार। धूमज्योतिः सलिलमरुतां सन्निपातः क्व मेघः सन्देशार्ताः क्व पटुकरणैः प्राणिभिः प्रापणीयाः इत्योत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे। कामार्ता हि प्रकृतिकृपणाश्चेतनाचेतनेषु जातं वंशे भुवनविदिते पुष्करावर्तकानां। जानामि त्वां प्रकृतिपुरुषं कामरूपं मघोनः तेनार्थित्वं त्वयि विधिवशात् दूरबन्धुर्गतोऽहं। याच्यामोघाभरमधिगुणे नादमे लप्तकामा सन्तप्तानां त्वमसि शरणं तत्पयोदप्रियायाः। सन्देशं मे हरधनपतिक्रोधविश्लेषितस्य गन्तव्या ते वसतिरलका नाम यक्षेश्वराणां। बाह्योद्यानस्थितहरशिरश्चन्द्रिकाधौतहर्म्या वामारूढं पवनपदवीमुद्गृहीतालकान्ताः प्रेक्षिष्यन्ते पथिकवनिता प्रत्ययादाश्वसन्त्यः। तस्सन्नद्धे विरहविधुरां त्वय्युपेक्षेत जायां न स्यादन्योऽप्यहमिव जनो यः पराधीनवृत्तिः। वां चावश्यं दिवसगणना तत्परामेकपत्नीम् अव्यापन्नामविहतगतिर्द्रक्षसि भ्रातृजायाम्। आशाबन्धः कुसुमसदृशं प्रायशो ह्यङ्गनानां सद्यः पाति प्रणयहृदयं विप्रयोगे रुणद्धि। मन्दं मन्दं नुदति पवनश्चानुकूलो यथा त्वां वामश्चायं नदति मधुरं चातकस्ते सगन्धः। गर्भाधानक्षणपरिचयान्नूनमाबद्धमालाः सेविष्यन्ते नयनसुभगं खेभवन्तं बलाकाः। कर्तुं यच्च प्रभवति महीमुच्छिलिन्द्रामवन्त्यां तच्छ्रुत्वा ते श्रवणसुभगं गर्जितं मानसोत्काः। आकैलासाद्विसकिसलयच्छेदपाथेयवन्तः सम्पत्स्यन्ते नभसि भवतो राजहंसाः सहायाः। आपृच्छस्व प्रियसखममुं तुङ्गमालिङ्गशैलं वन्द्यैः पुंसां रघुपतिपदैरङ्कितं मेखलासु। काले काले भवति भवतो यस्य संयोगमेत्य स्नेहव्यक्तिश्चिरविरहजं मुञ्चतो बाष्पमुष्णम्। मार्गं तावत् शृणु कथयतस्वत्प्रयाणानुरूपम् सन्देशं मे तदनुजलदश्रोष्यसि श्रोत्रपेयम्। खिन्नः खिन्नः शिखरिषु पदन्यस्य गन्तासि यत्र क्षीणः क्षीणः परिलघुपयस्रोतसां चोपभुज्य। अग्रे शृङ्गं हरति पवनः किंचिदित्युन्मुखीभिः दृष्टोत्साहश्चकितचकितं मुग्धसिद्धाङ्गनाभिः। स्थानादस्मात् सरसनिचुलादुत्पतोदङ्मुखः खम्
दिङ्नागानां पथि परिहरन् स्थूलहस्तावलेपान् रत्नच्छाया व्यतिकर इव प्रेक्षमेतत्पुरस्ताद् वल्मीकाग्रात् प्रभवति धनुःखण्डमाखण्डलस्य येन श्यामं वपुरतितरां कान्तिमापत्स्यते ते बर्हेणेव स्फुरितरुचिना गोपवेशस्य विष्णोः वैयायत्तं कृषिफलमिति भ्रुविकारानभिज्ञैः प्रीतिस्निग्धैर्जनपदवधूलोचनैः पीयमानः सद्यः क्षीरोत्कषणशुरभिक्षेत्रमारुह्यमालम् किञ्चित् पश्चात् व्रजलघुगतिर्भूय एवोत्तरेण त्वामासारप्रशमितवनोपप्लवं साधुमूर्ध्ना वक्षत्यध्वश्रमपरिगतं सानुमानाम्रकूटः नक्षत्रोऽपि प्रथमसुकृतापेक्षया संश्रयाय प्राप्ते मित्रे भवति विमुखः किं पुनर्यस्तथोच्चैः छन्नोपान्तः परिणतफलद्योतिभिः काननाम्रैः वैयारूढे शिखरमचलस्निग्धवेणीसवर्णे नूनं यास्यत्यमरमिथुनप्रेक्षणीयामवस्थां मध्ये श्यामस्तन इव भुवः शेषविस्तारपाण्डुः स्थित्वा तस्मिन् वनचरवधूभुक्तकुञ्जे मुहूर्तं तूयोत्सर्गद्रुततरगतिस्तत्परं वर्त्मतीर्णः रेवां द्रक्षस्युपलविषमे विन्ध्यपादे विशीर्णां भक्तिच्छेदैरिव विरचितां भूतिमङ्गे गजस्य अध्वक्लान्तं प्रतिमुखगतं सानुमानाम्रकूटः तुङ्गेन त्वां जलदशिरसा वक्षपिश्लाघमानः आसारेण त्वमपि शमयेस्तस्य नैदाघमग्निं सद्भावार्द्रः फलति न चिरेणोपकारो महत्सु तस्यास्तिक्तैर्वनगजमदैर्वासितं वान्तवृष्टिः जम्बूकुञ्जप्रतिहतरयं तोयमादाय गच्छेः अन्तः सारं घनतुलयितुं नानिलशक्षति त्वां रिक्तः सर्वो भवति लघुः पूर्णता गौरवाय नीपं दृष्ट्वा हरितकपिशं केसरैरर्धरूढैः आविर्भूतप्रथममुकुलाः कन्दलीश्चानुकच्छम् जग्ध्वारण्येष्वधिकसुरभिं गन्धमाघ्राय चोर्व्याः सारङ्गास्ते जललवमुचः सूचयिष्यन्ति मार्गम् अम्भोविन्दुग्रहणचतुरांश्चातकान् वीक्षमाणाः श्रेणीभूता परिगणनया निर्दिशन्तो बलाकाः वामासाद्यस्तनितसमये मानयिष्यन्ति सिद्धाः सोत्कम्पानि प्रियसहचरी सभ्रमालिङ्गितानि उत्पश्यामि द्रुतमपि सखे मत्प्रियार्थम् इयासोः कालक्षेपं ककुभसुरभौ पर्वते पर्वते ते शुक्लापाङ्गैः सदलनयनैः स्वागतीकृत्य केकाः प्रत्युद्यातः कथमपि भवान् गन्तुमाशु व्यवस्येत् पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैः नीडारम्भैर्गृहबलिभुजामाकुलग्रामचैत्याः पय्यासन्ने परिणतफलश्यामजम्बूवनान्ताः सम्पत्स्यन्ते कतिपयदिनस्थायि हंसादशार्णाः नीचैराख्यं गिरिमधिवसेस्तत्र विश्रामहेतोः वत्सम्पर्कात् पुलकितमिव प्रौढपुष्पैः कदम्बैः यः पुण्यश्रीरतिपरिमलोद्गारिभिर्नागराणाम् उद्दामानि प्रथयति शिलावेश्मभिर्यौवनानि विश्रान्तः सन् व्रजवननदीतीरजानां निषिञ्चन् उद्यानानां नवजलकणिर्यूथिकाजालकानि गण्डस्वेदापनयनरुजाक्लान्तकर्णोत्पलानां छायादानात् क्षणपरिजितः पुष्पलावीमुखानां वक्रः पन्था यदपि भवतः प्रस्थितस्योत्तराशां सौधोत्सङ्गप्रणयविमुखो मास्मभूरुज्जयिन्याः विद्युत्तामस्फुरितचकितैस्तत्र पौराङ्गनानां लोलापाङ्गर्यदि न रमसे लोचनैर्वञ्चितोऽसि तेषां दिक्षु प्रथितविदिशा लक्षणां राजधानीं
गत्वा सद्यः फलमविकलं कामुकत्वस्य लब्धा धीरोपान्तस्तनितसुभगं पास्यसि स्वादु यस्मात् सभ्रूभङ्गं मुखमिव पयो वेत्रवत्याश्चलोर्मे वीचिक्षोभस्तनितविहगश्रेणिकाञ्चीगुणायाः संसर्पन्त्या स्खलितसुभगं दर्शितावर्तनाभेः निर्विन्ध्यायाः पतिभवरसाभ्यन्तरः सन्निपत्य स्त्रीणामाद्यं प्रणयवचनं विभ्रमो हि प्रियेषु वेणीभूतप्रतनुसलिला तामतीतस्य सिन्धुः पाण्डुच्छाया तटरुहतरुभ्रंशिभिर्जीर्णपर्णैः सौभाग्यन्ते सुभगविरहावस्थया व्यञ्जयन्ती कार्श्यं तेन त्यजति विधिना सत्त्वयैवोपपाद्यः प्राप्यावन्ती नुदैन कथा कोविदग्रामवृद्धान् पूर्वोद्दिष्टामुपसरपुरीं श्रीविशालां विशालां स्वल्पीभूते सुचरितफले स्वर्गिणां कां गतानां शेषैः पुण्यैरितमिव दिवः कान्तिमत्खण्डमेकम् दीर्घीकुर्वन् पटुमदकलं कूजितं सारसानां प्रत्यूषेषु स्फुटितकमलामोदमैत्रीकषायः यत्र स्त्रीणां हरति सुरतग्लानिमङ्गानुकूलः क्षिप्रावातः प्रियतम इव प्रार्थनाचाटुकारः आरां स्तरलगुटिकान् कोटिशशङ्खशुक्तीः शश्पश्यामान् मरकतमणीनुन्मयूखप्ररोहान् दृष्ट्वा यस्यां विपणिरजितान् विद्रुमाणां च भङ्गान् संलक्ष्यन्ते सलिलनिधयस्तोयमात्रावशेषाः प्रद्योतस्य प्रियदुहितरं वत्सराजोऽत्र जर्षे हैमं तालद्रुमवनमभूदत्र तस्यैव राज्ञः अत्रोद्भ्रान्तः किल नलगिरिस्तम्भमुत्पाट्य दर्पात् इत्यागन्तून् रमयति जनो यत्र बन्धूनभिज्ञः जालोद्गीर्णैरुपजितवपुः केशसंस्कारधूपैः बन्धुप्रीत्या भवनशिखिभिर्दत्तनृत्योपहारः हर्मेष्वस्याः कुसुमसुरभिष्वद्वखेदं नयेथा लक्ष्मीं पश्यन् ललितवनिता पादरागाङ्कितेषु भर्तुः कण्ठच्छविरिति गणैः सादरं वीक्षमाणः पुण्यं यायास्त्रिभुवनगुरोर्धाम चण्डीश्वरस्य धूतोद्यानं कुवलयरजो गन्धिभिर्गन्धवत्याः तोयक्रीडा निरतयुवति स्नानतिक्तैर्मरुद्भिः अप्यन्यस्मिन् जलधरमहाकालमासाद्यकाले स्थातव्यन्ते नयनविषयं यावदत्येति भानुः कुर्वन् सन्ध्या बलिपटहतां शूलिनश्लाघनीयाम् आमन्द्राणां फलमविकलं लप्स्यसे गर्जितानां पादन्यासैः क्वणितर्शनास्तत्र लीलावधूतैः रत्नच्छाया खचितवलिभिश्चामरैः क्लान्तहस्ताः वेश्यास्त्वत्तो नखपदसुखान् प्राप्य वर्षाग्रबिन्दून् आमोक्षन्ते त्वयि मधुकरश्रेणिदीर्घान् कटाक्षान् पश्चादुच्चैर्भुजतरुवनं मण्डलेनाभिलीनः सान्ध्यं तेजःप्रतिनवजपा पुष्परक्तं दधानः नृत्तारम्भे हरपशुपतेरार्द्रनागाजिनेच्छां शान्तोद्वेगस्तिमितनयनं दृष्टभक्तिर्भवान्यां गच्छन्तीनां रमणवसतिं योषितां तत्र नक्तं रुद्धालोके नरपतिपथे सूचिभेद्यैस्तमोभिः सौदामन्या कनकनिकषस्निग्धया दर्शयोर्वीं तोयोत्सर्गस्तनितमुखरो मा च भुर्विक्लवास्ताः तां कस्याञ्चिद्भवनवलभौ सुप्तपारावतायां नीत्वा रात्रिं चिरविलसनात् खिन्नविद्युत्कलत्रः दृष्टे सूर्ये पुनरपि भवान् वाहयेदध्वशेषं मन्दायन्ते न खलु सुहृदामभ्युपेतार्थकृत्याः तस्मिन् काले नयनसलिलं योषितां खण्डितानां शान्तिं नेयं प्रणयिभिरतो वर्त्मभानोस्त्यजाशु
प्रालेयास्त्रं कमलवदनात् सोऽपि हर्तुं नलिन्याः प्रत्यावृत्तस्त्वैकरुधिः स्यादल्पभ्यसूयः गम्भीरायाः पयसि सरितश्चेतसीव प्रसन्ने छायात्मापि प्रकृतिसु भगो लप्स्यते ते प्रवेशम् तस्मादस्याः कुमुदविशदान्यर्हसि त्वं न धैर्यात् मोघीकर्तुं चटुलशपरोद्वर्तनप्रेक्षितानि तस्याः किञ्चित् करधृतमिव प्राप्तवानीरशाखम् हित्वा नीलं सलिलवसनं मुक्तरोधो नितम्बम् प्रस्थानं ते कथमपि सखे लम्बमानस्य भावि ज्ञातास्वादो विवृतजघनां को विहातुं समर्थः त्वन्निश्चन्दोच्छ्वसितवसुधा गन्धसम्पर्करम्यः स्रोतोरन्ध्रध्वनितसुभगं दन्तिभिः पीयमानः नीचैर्वास्यत्युपजिगमिषोर्देवपूर्वं गिरिं ते शीतो वायुः परिणमयिता काननोदुम्बराणाम् तत्र स्कन्दं नियतवसतिं पुष्पमेकीकृतात्मा पुष्पासारैः स्नपयतु भवान् व्योमगङ्गाजलार्द्रैः रक्षाहेतुर्नवशशिभृता वासवीनां च मूनाम् अत्यादित्यं हुतवः मुखे संहृतं तच्चितेजः ज्योतिर्लेखावलैगलितं यस्य बर्हं भवानी पुत्रप्रेम्णा कुवलयदलप्रापि कर्णे करोति धौतापाङ्गं हरशशिरुचा पावकेस्तं मयूरं पश्चादद्रिग्राणगुरुभिर्गर्जितैर्नर्तयेथाः आराध्यैनं शरवणभवं देवमुल्लङ्घिताध्वा सिद्धद्वन्द्वैर्जलकनभयाद्वीणिभिर्मुक्तमार्गः व्यालम्बेथासुरभितनयालं भजां मानयिष्यन् स्रोतो मूर्त्या भुवि परिणतां रन्ति देवस्य कीर्तिम् त्वय्या दातुं जलमवनते शार्ङ्गिणो वर्णचौरे तस्याः सिन्धो पृथमपि तनुं दूरभावात् प्रवाहम् प्रेक्षिष्यन्ते गगनगतयो नूनमावर्ज्य दृष्टिः एकं मुक्ता गुणमिव भुवस्थूलमध्येन्द्रनीलम् तामुत्तीर्य व्रजपरिजितभ्रुलता विभ्रमाणाम् पक्ष्मोत्क्षेपादुपरि विलसत् कृष्णशारप्रभाणाम् कुन्दक्षेपानुगमधुकर श्रीमुषामात्मबिम्बम् आत्रीकुर्वन् दशपुरवधू नेत्रकौतूहलानाम् ब्रह्मावर्तं जनपदमतच्छायया गाहमानः क्षेत्रं क्षत्रप्रधनभिशुनं कौरवं तद्भजेथाः राजन्यानां शितशरशतैर्यत्र गाण्डीवधन्वा धारापातैस्त्वमिव कमलान्नभ्यवर्षन्मुखानि ब्रह्मावर्तं जनपदमतच्छायया गाहमानः क्षेत्रं क्षत्रप्रधनपिशुनं कौरवं तद्भजेथाः तस्माद्गच्छेरनुकनखलं शैलराजावतीर्णां जह्नोः कन्यां सगरतनयस्वर्गसोपानपङ्क्तिं गौरीवक्त्रभ्रुकुटिरचनां या विहस्येव फेनैः शम्भो केशग्रहणमकरोदिन्दुलग्नोर्मिहस्ता तस्याः पातुं सुरगज इव व्योम्नि पश्चार्थलम्बी त्वं चेदच्छ स्फटिकविशदं तर्कयेस्तिर्यगम्भः तन्तर्पन्त्या सपदि भवतः स्रोतसिच्छाययासौ स्यादस्थानोपगतयमुना सङ्गमेवाभिरामा आसीनानां सुरभितशिलं नाभिगन्धैर्मृगाणां तस्या एव प्रभवमचलं प्राप्य गौरं तुषारैः वक्षस्यद्भश्रमविनयने तस्य शृङ्गे निषण्णः शोभां शुभ्रां तृणयनवृषोत्खातपङ्कोपमेयम् तं चेद्वायौ सरदि सरलस्कन्धसङ्घट्टजन्मा बाधे तोल्काक्षपितचमरी बालभारोदवाग्निः अर्हस्येनं शमयितुमलं वारिधारासहस्रैः आपन्नार्तिप्रशमनफला सम्पदो ह्युत्तमानाम् ये संरम्भोत्पतनरभसा स्वाङ्गभङ्गाय तस्मिन्
मुक्ताध्वानं सपदि शरभालङ्गयेयुर्भवन्तं तान् कुर्वीथास्तु मुलकरका वृष्टिपातावकीर्णान् केवानस्युः परिभवपदं निष्फलारम्भयत्नाः तत्र व्यक्तं दृशति चरणन्यासमर्थेन्दुमौलेः शश्वत्सिद्धैरुपचितबलिं भक्तिनम्रः परीयाः यस्मिन् दृष्टे कर्णविगमादुर्ध्वमुद्धूतपापाः कल्पिष्यन्ते स्थिरगणपदप्राप्तये श्रद्धधानाः शब्दायन्ते मधुरमनिलैः कीचकाः पूर्यमाणाः संरक्ताभिस्त्रिपुरविजयो गीयते किन्नराभिः निःश्रादस्ते मुरज इव चेत् कन्दरेषु ध्वनिः स्यात् सङ्गीतार्थो ननु पशुपतेस्तत्र भावी समग्रः प्रालेयाद्रेरुपतटमतिक्रम्य तां विशेषान् अंसद्वारं भृकुपति यशो वर्त्म तत्रोञ्चरन्ध्रम् तेनोदीचिं दिशमनुसरे स्तिर्यगायामशोभी श्यामपादो बलिन्यमनाभ्युद्य तस्यैव विष्णोः दत्त्वा चूर्ध्वं दशमुखभुजोच्छ्वासितप्रस्थसन्धेः कैलासस्य त्रिदशवनिता दर्पणस्यातिथि स्याः शृङ्गोत्सायैः कुमुदविशदर्यो वितत्यस्थितः खम् राशीभूतप्रतिदिनमिव त्र्यम्बकस्याट्टहासः उत्पश्यामि त्वयि तटगते स्निग्धभिन्नाञ्जनाभे सद्यकृत्तद्विरदशनच्छेदगौरस्य तस्य शोभामद्रे स्तिमितनयनप्रेक्षणीयां भवित्रीम् अंसन्यस्ते सति हलभृतो मेचके वाससीव हित्वा तस्मिन् भुजगवलयं शम्भुना दत्तहस्ता क्रीडाशैले यदि च विचरेत् पादचारेण गौरी भङ्गी भक्त्या विरचितवपुस्तम्भितान्तर्जलौघः सोपानत्वं कुरु मणितटारोहणायाग्रयायी तत्रावश्यं वलयकुलिशोद्घट्टनोद्गीर्णतोऽयं निश्यन्ति त्वां सुरयुवतयो यन्त्रधारागृहत्वं ताभ्यो मोक्षस्तव यदि सखे कर्मलब्धस्य न स्यात् क्रीडालोलाश्रवणपरुषैर्गर्जितैर्भाययेस्ताः हेमाम्भोजप्रसविसलिलं मानसस्याददानः कुर्वन् कामं क्षणमुखपटप्रीतिमैरावतस्य धुन्वन् कल्पद्रुमगिसलयान्यंशुकानीव वातैः नानाचेष्टैर्जलदललितैर्निर्विशेस्तं नगेन्द्रम् तस्योत्सङ्गे प्रणयिनैव स्रस्तगङ्गादुकूला न त्वं दृष्ट्वा न पुनरलकां यास्यसे कामचारिन् यावः काले वहति सलिलोद्गारमुच्चैर्विमाना मुक्ता जालग्रथितमलकं कामिनी वा प्रवृन्दम् इति पूर्वमेघः।